नमो भगवते वासुदेवाय। चतुर्थो स्कन्धः अथ एकादशोऽध्यायः। मैत्रेय उवाच निशम्य गददामेव मृषीणां धनुषी ध्रुवः संदत्तेऽस्त्रमुपस्पृश्य यन्नारायणनिर्मिदं सन्धीयमान एतस्मिन् मायागुह्यकनिर्मिताः क्षिप्रं विनेशुर्विदुर क्लेशाज्ञानोदये यथा तस्या शास्त्रं धनुषि प्रयुज्ञतः सुवर्णपुङ्खाहळहंसवाससः विनिसृता आविविशुद्विषद्बलं यथा वनं भीमरवाखिशिखण्डिनः तैस्तिग्मधारै प्रदने शिलीमुखै रतितस्तद पुण्यजना उपद्रुताः तमभ्यधावन् कुपिता उदायुधाः सुपर्णमुन्नद्धफना इवाहयः सतान् पृषत्कैरभिवधावतो मृते निकृत्तबाहुरुशिरोदरोदरान् निनाय लोकं परमर्कमण्डलं व्रजन्ति निर्भिद्य यमूर्ध्वरेतसः तान् हन्यमानानभिवीक्ष्य गुह्यकां ननागसञ्चिस्तगतेन भूरिशः औतानपादिं कृपया पितामहो मनुर्जगादोपगतः सहर्षिभिः मनुरुवाच अलं वत्सातिरोषेण तमोद्वारेण पाप्मना येन पुण्यजनानेतान् नवधीस्त्वमगागसः नास्मत्कुलौचितं ताद कर्म इदस्तद्विगर्हितं वधो यदुपदेवानाम् आरब्धे स्कृतैस्तसां धन्वेकस्यापराध प्रागं सा बहवो हताः भ्रातुर्वद्धाभिदप्तेन त्वय्याङ्गभातृवत्सलः नायं मार्गो हि दासाधूनां ऋषिकेशानुवर्तिनां यदात्मानं परागृह्य पशुवद्भूतवैशसं सर्वभूतात्मभावेन भूतावासं हरिं भवान् आराध्यापदुराराध्यं विष्णोत्स्थल्परमं पदं सत्वं हरेरनुध्याद तत्पुंसामभिसम्मदः कथं त्ववद्यं कृतवान् ननु शिक्षन् सदाम्रतं तिदीक्षया करुणया मैत्र्या चाखिलं तज्जन्तुषु समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति सम्प्रसन्ने भगवति पुरुषप्राकृतैर्गुणैः विमुक्तो जीवनिर्मुक्तो ब्रह्मनिर्वाणमृच्छति भूतैः पञ्चभिरारब्धैर्रश्योत्पुरुषद एव हि तयोर्व्यवास्यात् सम्भूर्तिर्योषित् पुरुषयोरिह एवं प्रवर्तते सर्ग स्थितिः संयम एव च गुणव्यक्तिकराद्राजन् मायया परमात्मनः निमित्तमात्रं तत्रासीन् निर्गुणः पुरुषर्षभः व्यक्ता अव्यक्तामिदं विश्वं यत्र भ्रमति लोकवद् सद्खद्विलं भगवान् कालशक्त्या गुणप्रवाहेण विभक्तवीर्यकां करोत्यकर्तैव निहन्त्य हन्ता चेष्टा विभून्म खलु दुर्विभाव्या सोऽनन्दोदकरकाल अनादिरादिकृतव्ययः जनं जनेन जनयन् मारण्यमृदनान्दकं न वै स्वपक्षोऽस्य विपक्ष एव वा परस्य मृत्योर्विशदः समं प्रजाः तं दादवामनुदावन्द्यनीश यदा रजांस्य निलम्बूतसङ्खाः आयुष्योपचयं जन्तो तदैवोपचयं विभुः उभाभ्यां रहितस्वस्थ्यो दुःखस्य विददात्यसौ केचित् कर्म वदन्त्येनं स्वभावपरे नृप एके कालं परे दैवं पुंसः काममुदापरे अव्यक्तस्य प्रमेयस्य नानाशक्त्युदस्य च न वै चिकीर्षितं ताद को वेदान्तस्वसम्भवं न चैत्ये पुत्रगभ्रातुर्हन्तारोदनदानुगाः विसर्गदानयोस्ताद पुंसो दैवं हि कारणं स एव विश्वं सृजति स एवावदिहन्ति च अथापि ह्यनकं कारान् आज्यते गुणकर्मभिः एष भूतानि भूतात्मा भूतेषु
सर्वभूतभावनः स्वशक्त्या मायया युक्त सृजत्यत्ति च पादि च तमेव मृत्युममृतं तातदैवं सर्वात्मनोपैहि जगत्परायणं यस्मै बलिं विश्वसृजो हरन्ति गावो यदा वै न सिदामयन्त्रिताः यः पञ्चवर्षो जननी त्वविहाय माधुसपत्न्या वजसा भिन्नवर्मा वनं गतस्तपसा प्रत्यगक्ष आराध्यमेभे मूर्ध्निपदं त्रिलोक्याः तमेन मङ्गात्मनि मुक्तविग्रहे व्यपाश्रितं निर्गुणमेकमक्षरम् आत्मानमनिच्छ विमुक्तदात्म्यं दृश्यसन्मिदं पद्म देववत्सत्प्रीयते प्रीतीयते त्वं प्रत्यगात्मनि तदा भागवतनन्द्य आनन्दमात्र उपपन्न समस्तशक्तौ भक्तिं विदाय परमां शनकैरविद्या ग्रन्थिं बिभेत्स्यसि ममाहमिति प्रडूढं संयच्चरोषं भद्रं ते प्रदीपं श्रेयसां परं श्रुतेन भूयसा राजन् न खेदानं यथाम्ययं येनोपसृष्टात् पुरुषार् लोक उद्विज्यते वृशं न बुद्धस्त्वद्वशं गच्छेदिन् छन्न भयमात्मनः हेलनं गिरिशभ्राधुर् धनस्य त्वया सुकृतं यजघ्नैवरवान् पुण्यजनान् भादृघ्नानिधिर्मर्षितः तं प्रसादय वत्साशु सन्नत्या प्रश्रयोक्तिभिः न यावन्महतां तेजः कुलं नोऽपि भविष्यति एवं स्वायम्भुवः पौत्रम् अनुशास्य मनुर्ध्रुवं तेनाभिवन्दितः साकं ऋषिभिः स्वपुरं ययौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे एकादशोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।